अथ 70तमः सर्गः। नरान्तकम् हतम् दृष्ट्वा चुक्रुषुर्नैरृतर्षभाः देवान्तकस्त्रिमूर्धा च पौलस्त्यश्च महोदरः आरूढो मेघसङ्काशम् वारणेन्द्रम् महोदरः बालिपुत्रम् महावीर्यमभिदुद्राववेगवान् भ्रातृव्यसनसन्तप्तस्तदा देवान्तको बली आदाय परिघम् घोरमङ्गदम् समभिद्रवत् रथमादित्यसङ्काशम् युक्तम् परमवाजिभिः आस्थाय त्रिशिरावीरो वालिपुत्रमथाभ्यगात् सत्रिभिर्देवदर्पघ्नैराक्षसेन्द्रैरभिद्रुतः वृक्षमुत्पाटयामास महाविटपमङ्गदः देवान्तकाय तम् वीरश्चिक्षेप सहसाङ्गदः महावृक्षम् महाशाखम् शक्रो दीप्तामिवाशनिम् त्रिशिरास्तम् प्रचिच्छेद शरैराशीविशोपमैः स वृक्षम् कृत्तमालोक्य उत्पपात तदाङ्गदः सववर्ष ततो वृक्षाञ्चिलाश्च कपिकुञ्जरः तान् प्रचिच्छेद सङ्क्रुद्धस्त्रिशिरानिशितैः शरैः परिघाग्रेण तान् वृक्षान् बभञ्ज स महोदरः त्रिशिराश्चाङ्गदम् वीरमभिदुद्रावसायकैः गजेन समभिद्रुत्य वालिपुत्रम् महोदरः जघानोरसि सङ्क्रुद्धस्तोमरैर्वज्रसन्निभैः देवान्तकश्च सङ्क्रुद्धः परिघेण तदाङ्गदम् उपगम्याभिहत्याशु व्यपचक्राम वेगवान् सत्रिभिर्नैरृतः श्रेष्ठैर्युगपत्समभिद्रुतः न विव्यथे महातेजा वालिपुत्रः प्रतापवान् स वेगवान् महावेगम् कृत्वा परमदुर्जयः तलेन समभिद्रुत्य जघानास्य महागजम् तस्य तेन प्रहारेण नागराजस्य संयुगे पेततुर्नयने तस्य विननाश सकुञ्जरः विषाणम् चास्य निष्कृष्य वालिपुत्रो महाबलः देवान्तकमभिद्रुत्य ताडयामास संयुगे स विह्वलस्तु तेजस्वी वातोद्धूत इव द्रुमः लाक्षारससवर्णम् च शुस्रावरुधिरम् महत् अथाश्वस्य महातेजाः कृच्छ्राद्देवान्तको बली आविध्य परिघम् वेगादाजघान तदाङ्गदम् परिघाभिहतश्चापि वानरेन्द्रात्मजस्तदा जानुभ्याम् पतितो भूमौ पुनरेवोत्पपातः तमुत्पतन्तम् त्रिशिरास्त्रिभिर्बाणैरजिह्वगैः घोरैर्हरिपतेः पुत्रम् ललाटेऽभिजघानः ततोऽङ्गदम् परिक्षिप्तम् त्रिभिर्नैरृतपुङ्गवैः हनूमानथ विज्ञाय नीलश्चापि प्रतस्थतुः ततश्चिक्षेप शैलाग्रम् नीलस्त्रिशिरसे तदा तद्रावणसुतो धीमान् बिभेदनिशितैः शरैः तद्बाणशतनिर्भिन्नम् विदारितशिलातलम् स विस्फुलिङ्गम् सज्ज्वालम् निपपातगिरेः शिरः स विजृम्भितमालोक्य हर्षाद्देवान्तको बली परिघेणाभिदुद्राव मारुतात्मजमाहवे तमापतन्तमुत्पत्य हनूमान् कपिकुञ्जरः आजघान तदा मूर्ध्नि वज्रकल्पेन मुष्टिना शिरसि प्राहरद्वीरस्तदा वायुसुतो बली नादेनाकम्पयच्चैव राक्षसान् स महाकपिः समुष्टिनिष्पिष्टविभिन्नमूर्धा निर्वान्तदन्ताक्षिविलम्बिजिह्वः देवान्तको राक्षसराजसूनुर्गतासुरुर्व्याम् सहसा पपात तस्मिन्हते राक्षसयोधमुख्ये महाबले संयति देवशत्रौ क्रुद्धस्त्रिशीर्षा निशितास्त्रमुग्रम् ववर्ष नीलोरसि बाणवर्षम् महोदरस्तु सङ्क्रुद्धः कुञ्जरम् पर्वतोपमम् भूयः समधिरुह्याशु मन्दरम् रश्मिवानिव ततो बाणमयम् वर्षम् नीलस्योपर्यपातयत् गिरौ वर्षम् तडिच्चक्रचापवानिवतो यदः ततः शरौघैरभिवृश्यमाणो विभिन्नगात्रः कपि सैन्यपालः नीलो बभूवाथ विसृष्टगात्रो विष्टम्भितस्तेन महाबलेन ततस्तु नीलः प्रतिलब्धसं यः शैलम् समुत्पाट्य सवृक्षखण्डम्
ततः समुत्पत्य महोग्रवेगो महोदरम् तेन जघानमूर्ध्नि ततः स शैलाभिनिपातभग्नो महोदरस्तेन महाद्विपेन व्यामोहितो भूमितले गता स्वः पपातवज्राभिहतो यथाद्रिः पितृव्यम् निहतम् दृष्ट्वा त्रिशिराश्चापमाददे हनूमन्तम् च सङ्क्रुद्धो विव्याधनिशितैः शरैः स वायुसूनुः कुपितश्चिक्षेपशिखरम् गिरेः त्रिशिरास्तच्छरैस्तीक्ष्णैर्बिभेद बहुधा बली तद्व्यर्थम् शिखरम् दृष्ट्वा द्रुमवर्षम् तदा कपिः विससर्जरणे तस्मिन् रावणस्य सुतम् प्रति तमापतन्तमाकाशे द्रुमवर्षम् प्रतापवान् त्रिशिरानिशितैर्बाणैश्चिच्छेद च ननाद च हनूमांस्तु समुत्पत्य हयम् त्रिशिरसस्तदा विददारनखैः क्रुद्धो नागेन्द्रम् मृगराडिव अथ शक्तिम् समासाद्य कालरात्रिमिवान्तकः चिक्षेपानिलपुत्राय त्रिशिरा रावणात्मजः दिवः क्षिप्तामिवोल्काम् ताम् शक्तिम् क्षिप्तामसङ्गताम् गृहीत्वा हरिशार्दूलो बभञ्ज च ननाद च ताम् दृष्ट्वा घोरसङ्काशाम् शक्तिम् भग्नाम् हनूमता प्रहृष्टा वानरगणा विने दुर्जलदा यथा ततः खड्गम् समुद्यम्य त्रिशिरा राक्षसोत्तमः निचखान तदा खड्गम् वानरेन्द्रस्य वक्षसि खड्गप्रहाराभिहतो हनूमान् मारुतात्मजः आजघान त्रिमूर्धानम् तलेनोरसि वीर्यवान् सतलाभिहतस्तेन स्रस्तहस्तायुधो भुवि निपपातमहातेजास्त्रिशिरास्त्यक्तचेतनः स तस्य पततः खड्गम् तमाच्छिद्य महाकपिः ननादगिरिसङ्काशस्त्रासयन् सर्वराक्षसान् अमृष्यमाणस्तम् घोषमुत्पपात निशाचरः उत्पत्य च हनूमन्तम् ताडयामास मुष्टिना तेन मुष्टिप्रहारेण सञ्चुकोपमहाकपिः कुपितश्च निजग्राह किरीटे राक्षसर्षभम् स तस्य शीर्षाण्यसि नाशितेन किरीटजुष्टानि सकुण्डलानि क्रुद्धः प्रचिच्छेदसुतो निलस्य त्वष्टुः सुतस्येव शिरांसि शक्रः तान्यायताक्षाण्यगसन्निभानि प्रदीप्तवैश्वानरलोचनानि पेतुः शिरांसीन्द्ररिपोः पृथिव्याम् ज्योतींषुमुक्तानि यथार्कमार्गात् तस्मिन् हते देवरिपौ त्रिशीर्षे हनूमता शक्रपराक्रमेण नेदुः प्लवङ्गाः प्रचचाल भूमि रक्षांस्यथो दुद्रुविरे समन्तात् हतम् त्रिशिरसम् दृष्ट्वा तथैव च महोदरम् हतौ प्रेक्ष्य दुराधर्षौ देवान्तकनरान्तकौ चुकोपपरमामर्षि मत्तो राक्षसपुङ्गवः जग्राहार्चिष्मतीम् चापि गदाम् सर्वायसीम् तदा हेमपट्टपरिक्षिप्ताम् मांसशोणितफेनिलाम् विराजमानाम् विपुलाम् शत्रुशोणिततर्पिताम् तेजसा सम्प्रदीप्ताग्राम् रक्तमाल्यविभूषिताम् ऐरावत महापद्मसार्वभौमभयावहाम् गदामादाय सङ्क्रुद्धो मत्तो राक्षसपुङ्गवः हरीन् समभिदुद्रावयुगान्ताग्निरिवज्ज्वलन् अथर्षभः समुत्पत्य वानरो रावणानुजम् मत्तानीकमुपागम्य तस्थौ तस्याग्रतो बली तम् पुरस्तात् स्थितम् दृष्ट्वा वानरम् पर्वतोपमम् आजघानोरसि क्रुद्धो गदया वज्रकल्पया सतयाभिहतस्तेन गदया वानरर्षभः भिन्नवक्षाः समाधूतः स्वस्रावरुधिरम् बहु ससम्प्राप्य चिरात् संज्ञामृषभो वानरेश्वरः क्रुद्धो विस्फुरमाणौष्ठो महापार्श्वमुदैक्षत स वेगवान् वेगवदभ्युपेत्यतम् राक्षसम् वानरवीरमुख्यः संवर्त्य मुष्टिम् सहसा जघानबाह्वन्तरे शैलनिकाशरूपः सकृत्तमूलः सहसेव वृक्षः क्षितौ पपातक्षतजोक्षिताङ्गः ताम् चास्य घोराम् यमदण्डकल्पाम् गदाम् प्रगृह्याशु तदा ननाद
मुहूर्तमासीत् स गतासु कल्पः प्रत्यागतात्मा सहसासुरारिः उत्पत्य सन्ध्याभ्रसमानवर्णस्तम् वारिराजात्मजमाजघान समूर्च्छितो भूमितले पपात मुहूर्तमुत्पत्य पुनः स संज्ञः तामेव तस्याद्रिवराद्रिकल्पाम् गदाम् समाविध्य जघान सङ्ख्ये सा तस्य रौद्रा समुपेत्य देहम् रौद्रस्य देवाध्वरभिप्रशत्रोः बिभेदवक्षः क्षतजम् च भूरि सुस्रावधात्वम् भ इवाद्रिराजः अभिदुद्राववेगेन गदाम् तस्य महात्मनः ताम् गृहीत्वा गदाम् भीमामाविध्य च पुनः पुनः मत्तानीकम् महात्मा स जघानरणमूर्धनि स स्वया गदया भग्नो विशीर्णदशने क्षणः निपपात ददामत्तो वज्राहत इवाचलः विशीर्णनयने भूमौ गतसत्त्वे गतायुषी पतिते राक्षसे तस्मिन् विद्रुतम् राक्षसम् बलम् तस्मिन् हते भ्रातरिरावणस्य तन्नैरृतानाम् बलमर्णवाभम् त्यक्तायुधम् केवल जीवितार्थम् दुद्रावभिन्नार्णवसन्निकाशम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 70तमः सर्गः।